ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैषिकप्रकरणे भवामः। शैषिकप्रकरणस्यास्य तृतीयः पाठः गतः पाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् तृतीये पाठे अस्माभिः सर्वादौ कत्र्यादिभ्यो ढकञ् इति सूत्रस्य नागरेयकः इति तत्र रूपं साधितं। ततश्च तत्र ग्रामात् इत्यस्यापि अनुवर्तनं भवति, अतः ग्रामे अकः इत्यपि रूपं साधितं। ततश्च अग्रिमं सूत्रं तत्र पठितं कुलकुक्षिग्रीवाभ्यश्वास्यलङ्कारेषु इति। नाम श्वार्थे कुलशब्दात् ढकञ्, अस्यर्थे कुक्षिशब्दात् ढकञ्, अलङ्कारार्थे च ग्रीवाशब्दात् ढकञ् अथवा अलङ्कारे वाच्ये अथवा तत्र असौ वाच्ये अथवा शुनि वाच्ये तत्र जातादिः इत्यस्मिन् अर्थे कुलकुक्षिग्रीवा इति एतेभ्यः शब्देभ्यः ढकञ् प्रत्ययः भवति। तत्र क्रमशः अस्माभिः कौलेयकः, कौक्षेयकः, ग्रैवेयकः इत्यादीनि उदाहरणानि दृष्टानि। प्रत्युदाहरणानि अपि तत्र दृष्टानि। कौलः अन्यः, ग्रैवः अन्यः इति। नाम अलङ्कारभिन्नः कश्चन ग्रीवायां यदि वर्तते सः ग्रैवः भवति इति चिन्तितं। ततश्च अग्रिमं सूत्रं तत्र पठितं नद्यादिभ्यो ढक् इति। तत्र नद्यादिगणे पठिताः शब्दाः दृष्टाः, तेभ्यः अपि तत्र जातादिः इत्यस्मिन् अर्थे ढक् प्रत्ययः भवति। तेभ्यः ढक् इति प्रत्ययः भवति, न तु ढकञ्। नादेयं, माहेयं, वाराणसेयम् इत्यादीनि रूपाणि तत्र साधितानि। ततश्च अग्रिमं सूत्रं पठितं दक्षिणापश्चात् पुरसस्त्यक् इति। तस्य दक्षिणापश्चात् पुरुष इति एतेभ्यः शब्देभ्यः त्यक् प्रत्ययः भवति, तत्र जातादिः इत्यस्मिन् अर्थे इति अर्थः तत्र दृष्टः। ततश्च तत्र कापिष्याष्फक् इति अग्रिमं सूत्रं पठितं। कापिष्यां जातादिः इत्यस्मिन् अर्थे ष्फक् इति प्रत्ययः भवति। कापिशायनं मधु इति अस्माभिः रूपं पठितं। स्त्रीलिङ्गे तत्र कापिशायनी द्राक्षा इति रूपं पठितं। ष्फकः षित्वात् ङीष् भवति इति च दृष्टम्। ततः सूत्रं पठितं रङ्कोरमनुष्येण च। तत्र नाम अण अपि भवति, फक् अपि भवति। रङ्कु इति शब्दात् अमनुष्यार्थे गम्यमाने अतः राङ्कवः गौः इति। तर्हि रङ्कुशब्दात् जातादिः इत्यस्मिन् अर्थे तत्र अमनुष्यवाच्ये गौः इति अमनुष्यवाच्ये रङ्कुशब्दात् तत्र अणपि भवति, फक् अपि भवति। अतः राङ्कवः गौः इत्यपि रूपं भवति, राङ्कवायणः गौः इत्यपि रूपं भवति। तत्रैव प्रत्युदाहरणं यत् अमनुष्ये वाच्ये तु तत्र राङ्कवकः मनुष्यः इत्येव तत्र उदाहरणं भवति, प्रत्युदाहरणं भवति। तत्र नैव आमां राङ्कवकः तत्र अग्रे वक्ष्यमाणः वुञ् भवति, मनुष्यतत्स्थयोर्वुञ् इति।
ततः परं सूत्रं पठितं द्युप्रागपागुदप्रतीचो यत् इति। दिव प्राञ्च अपाञ्च उदञ्च प्रतीञ्च इति एतेभ्यः शब्देभ्यः यत् प्रत्ययः भवति तत्र जातादिः अर्थे इति तस्य अर्थः दृष्टः। दिव्यं प्राच्यम् अपाच्यम् उदीच्यं प्रतीच्यम् इत्यादीनि उदाहरणानि साधितानि। ततः परं कन्थायाष्ठक् इति सूत्रं पठितं। कन्थाशब्दात् ठकि सति नाम कन्थाशब्दात् ठक् भवति तत्र जातादिः इत्यस्मिन् अर्थे कान्थिकः इति रूपं साधितं। ततः परं वर्णो वुक् इति सूत्रं पठितं। तत्र वर्णसमीपदेशः अपि वर्णुः एव भवति। तद्विषयार्थवाचि कन्थाशब्दात् वुक् स्यात् इति तस्य अर्थः दृष्टः। काव्यस्य तत्र पद्यं प्रस्तुत्य ग्रन्थकारेण यद् उदाहरणं दत्तं तत् कान्थकम् इति तस्य पठितं। यथा हि जातं हिमवत्सु कान्थकम् इति कस्यचित् काव्यस्य पद्यमुद्धृत्य तस्मिन् कान्थकम् इति प्रयोगः प्रयुक्तः। तदुदाहरणं वर्णौ वुक् इति सूत्रस्य उदाहरणं कविना प्रयुक्तं वर्तते। अतः तदादाय प्रकृते प्रदर्शितम् उदाहरणम्। एतावान् विषयः अस्माभिः गतपाठे पठितः। अधुना तावत् तत्र वयम् अग्रिमस्य सूत्रस्य पठनं करिष्यामः। गतः पाठः एतावत् पर्यन्तञ्च अयं गतः पाठः नाम पूर्वं पठितः पाठः तृतीयः पाठः आसीत्। अधुना अस्य तत्र शैषिकप्रकरणस्य चतुर्थस्य पाठस्य अयम् आरम्भः भवति। अस्मिन् चतुर्थे पाठे अग्रिमं सूत्रं पठनीयं। ततः पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः का आसीत् ताम् एकवारं पठामः। तथा च वर्णुसमीपदेशो वर्णुः तस्मिन् या कन्था तद्वाचकात् वुक् स्यात् इति यावत् इति। इतः अग्रे व्याख्याता कथयति नाम सूत्रारम्भं करोति। सूत्रञ्च मूले इत्थं किम् अव्ययात्यप् इति। तत्र सूत्रस्य पदच्छेदं यदि पश्यामः सूत्रे द्वे पदे भवतः अव्ययात् इति पञ्चमी विभक्तेः एकवचनं तत्र भवति। त्यप् इति प्रथमाविभक्तेः एकवचनं भवति। तत्र अव्ययं नाम किं भवति इति वयं जानीमः। तत्र अव्ययप्रकरणे अस्माभिः अव्ययं सुष्ठु ज्ञातं। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्ययेति तदव्ययम् इति। ततश्च तत्र त्यप् इति तत्र प्रथमान्तं भवत्येव। ततश्च अस्माभिः तस्य सूत्रस्य अर्थः भवति कर्तव्यः। प्रकृते अनुवर्तनम् इति पश्यामश्चेत् शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वं लभ्यते। कः अर्थः? अव्ययात् नाम अव्ययं यद्भवति तस्मात् तत्र जातादिः इत्यस्मिन् अर्थे अथवा शैषिके अर्थे इति वक्तव्यं। तत् शैषिकेषु एव तत्र जातादयः अर्थाः अपि वर्तन्ते। अतः कः प्रत्ययः भवति? त्यप् इति प्रत्ययः भवति। त्यपः किम् अवशिष्यते? त्या इति अवशिष्यते। पकारः तु इतसंज्ञत्वात् लुप्यते। समीचीनम्। किञ्च अत्र नियामकम् एकं वार्तिकम्। तद्वार्तिकम् इत्थम् अग्रे पठ्यते। अमेह क्वत्तसित्रेभ्य एव नाम सर्वेभ्यः अपि अव्ययेभ्यः अयं त्यप् शैषिकः भवति इति नास्ति। परिगणितानि एव अव्ययानि सन्ति येभ्यः अयं त्यप् शैषिकः भवति। तत्र परिगणनं
वार्तिककृता कृतं वर्तते। सः कथयति अमेह क्वत्तसित्रेभ्यः पञ्चमी विभक्तेः एकवचनं भवति। एव एव इति अव्ययं भवति, निर्धारणार्थम् एवकारः प्रयुक्तः। एवं खलु। तर्हि तत्र वार्तिकस्य प्रथमस्य पदस्य विग्रहः ज्ञेयः। अमा च, इह च, क्व च, तश्च, त्र च, तश्च त्रश्च। अमेह क्वतसि त्राः तेभ्यः, अमेह क्वतसि त्रेभ्यः। प्रकृते अमा नाम वार्तिके अमा इति अव्ययं पठितम्, इह इति अव्ययं पठितं, क्व इत्यपि अव्ययम् अस्ति। तस्त्र इति द्वौ प्रत्ययौ स्तः, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अर्थात् तस् प्रत्ययान्ताः अथवा तसि प्रत्ययान्ताः, तसि इत्यस्य तस् अवशिष्यते अतः। अपि च त्र प्रत्ययान्ताः पञ्चम्यास्तसेः तसि प्रत्ययस्य विधानम् अग्रे पठिष्यामः। सप्तम्यास्त्रल् इति त्रल् प्रत्ययस्य विधानमपि अस्माभिः अग्रे पठिष्यते। अतः प्रकृते तत्र एभ्यः एव अत्र कति सन्ति? अमा, इह, क्व, तसि अर्थात् तस् प्रत्ययान्तानि अव्ययानि, त्र अर्थात् त्रल् प्रत्ययान्तानि अव्ययानि, पञ्च विधानि अव्ययानि अत्र परिगणितानि। तेभ्यः एव अयं त्यप् भवति, न तु सर्वस्मादपि अव्ययात् इति। एवं किल। तत्र व्याख्याता तदेव कथयति। अमा, इह, क्व, तसि, त्र एभ्यः एव अव्ययेभ्यः त्यप् प्रत्ययः इति परिगणनवार्तिकं नाम वार्तिके परिगणनं क्रियते इति मूले कथयति। नाम अमात्यः इति रूपम् अग्रे साधनीयं वर्तते। तदर्थम् अमा शब्दस्य अर्थं कथयति। किम्? अमान्तिकसहार्थयोः नाम अमा इति यद् अव्ययं वर्तते तदव्ययम् अन्तिक अपि च सः इत्यनयोः अर्थयोः भवति। अमा अर्थात् समीपं, सः अर्थात् साहचर्यं। तदर्थद्वये अमा इति अव्ययं प्रयुज्यते, यच्च अमावास्या, अमावस्या इत्यादिषु रूपेषु अपि श्रूयते। एवं खलु। तर्हि रूपं साध्यते अमात्यः प्रसिद्धः शब्दः भवद्भिः श्रुतः स्यात्, काव्येषु भवतु। तत्र उच्यते अमात्य इति अग्रे उच्यते। समीपे सः वा जातः, यः समीपे जातः अथवा सः साहित्ये साहचर्ये वा जातः इत्यस्मिन् अर्थे अमा इति शब्दात् अव्ययात् त्यपु इति प्रत्ययः भवति। त्यपः त्य इति अवशिष्यते। अमात्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तत्र अमात्यः इति रूपं सिद्धं भवति। यथा भारतदेशस्य अमात्यः वर्तते पाकिस्तानदेशः, अर्थात् समीपस्थः देशः वर्तते। अथवा मम सुहृद् अमात्यः अस्ति, अर्थात् समीपे एव तिष्ठति। राज्ञः एषः मन्त्रिः, एषः मन्त्री तस्य अमात्यः अस्ति, अर्थात् तस्य समीपे एव तिष्ठति इति। एवं खलु। ततश्च अग्रे द्वितीयं यत् परिगणितं वार्तिके तत् किम्? अव्ययम् इह। तत्र इहत्यः अर्थात् इह अस्य अर्थः अत्र इति भवति। नाम इह जातादिः अथवा इह भवः इति शैशिके अर्थे इह शब्दात् त्यप् प्रत्ययः इहत्यः। ततः क्वत्यः, क्व शब्दात् त्यप् प्रत्ययः क्वत्यः। नाम कुत्र जातः, कुत्र यद्यपि छन्दसि प्रयुज्यते इति कश्चन वैयाकरणसिद्धान्तः, अतः
कुत्र जातः अथवा क्व जातः इत्यस्मिन् अर्थे अथवा क्व भवः इत्यस्मिन् अर्थे क्वत्यः प्रश्नार्थमेव अस्य प्रयोगः भवति। ततः ततस्त्यः इति। ततः तत्र जातः अथवा ततः भवः, सः ततस्त्यः प्रकृते। ततस् इति तत्र तच्छब्दात् तसि प्रत्यये कृते ततस् इति अव्ययं सिद्ध्यति। ततः इति कथयामः खलु। ततः इतः कुतः, कुतः अपि तसि प्रत्ययान्तः एव। अतः ततस् इति सकारान्तात् त्यप्रत्ययः, ततस्त्य सुप्रत्ययः सस्य ऋत्वविसर्गः ततस्त्यः, एवं खलु। एवमेव कुतस्त्यः इत्यपि भवितुम् अर्हति, यतः तत्रापि तसि इति प्रत्ययः वर्तते। अतः अग्रे तत्रत्यः, तत्र इत्यत्र त्रल् इति प्रत्ययः वर्तते, वार्तिके तस्य परिगणनं कृतं खलु। अतः तत्र जातः तत्र भवः इत्यस्मिन् अर्थे त्यप्रत्ययः तत्रत्यः, कुत्रत्यः, सर्वत्रत्यः, एकत्रत्यः इत्यादीनि अन्यानि अपि उदाहरणानि ज्ञेयानि येषाम् अन्ते प्रत्ययः भवति, नाम अथवा त्रल् प्रत्ययः भवति। त्रलः एषः शेषः भवति, स च त्रल् अग्रे पठिष्यते। एवं किल। अग्रे प्रत्युदाहरणम् उपस्थाप्यते, तत्र कथयति। किं कथयति तत् पश्यन्तु। आम्, परिगणनं किम् आदौ पृच्छति, नाम वार्तिकेन तत्र चितानामेव पञ्चानाम् एतेषां परिगणनं कुतः कृतम् इति चेत्, वार्तिकपरिगणितेभ्यः बहिर्भूतेभ्यः अव्ययेभ्यः अयन्त्यप् यथा न स्यात् तदर्थं परिगणनम् अपेक्षितम् इत्युच्यते। तच्च कुतः अनिष्टं भविष्यति, अनिष्टानि रूपाणि लप्स्यन्ते। अतः ऋषिणा अस्माकं कृते परिगणनं कृत्वा प्रदत्तं, भोः स्वीकुर्वन्तु, एभ्यः एव कुर्वन्तु, अन्यत्र न दृश्यते। अन्यत्र न दृश्यते इति अत्रैव च दृश्यते इति सर्वं द्रष्टुं सः ऋषिः सामर्थ्यवान्, सः योगबलेन सर्वं दृष्टवान्। तस्य तपः, तस्य स्वाध्यायः, तस्य शास्त्रेषु अनितरसाधारणगतिः एव तत्र तपः भवति, योगः च भवति, योगबलं च भवति। अस्तु, ततः अग्रे किं प्रत्युदाहृतम्, औपरिष्ट इति। सम्यक्, तत्र औपरिष्टः इति उपरि, तदा उपरि भवः अथवा उपरि जातः इत्यस्मिन् अर्थः। उपरि इत्यपि अव्ययम् अस्ति, तद् वार्तिके न परिगणितं, न परिगणितम् इति कृत्वा तस्मात् त्यप्रत्ययः न भवति। विग्रहः मूले एव उच्यमानः वर्तते। किम्, उपरिष्टाद् भवः औपरिष्टः, तर्हि तत्र उपरि इत्यस्मात् शब्दात् तत्र शेषे इत्यनेन सूत्रेण तत्र भवः इत्यस्मिन् अर्थे तत्र अणप्रत्ययः औत्सर्गिकः भवति। अतः उपरि अण। अव्ययानां भमात्रे टिलोपः इत्यनेन वार्तिकेन उपरि इत्यत्र विद्यमानस्य इकारस्य लोपः, यद्यपि यस्य इत्यनेन अपि शक्यं, परन्तु अव्ययेभ्यः विशेषेण टिलोपविधानम् अस्ति। अतः तेन अत्र इकारस्य लोपः कर्तव्यः। आदिवृद्धिः औपर् अ, नैव उपरिष्टाद् भवः औपरिष्टः इति खलु साध्यते तेन। सत्यम्, ओहो क्षन्तव्यः। अहं अत्र उपरि इति अव्ययं नास्ति, अत्र उपरिष्टात् इति अव्ययम् अस्ति। अहमेव भ्रान्तः, क्षन्तव्यः। उपरि इति एकम् अव्ययं भवति, उपरिष्टात् इति अपरम् अव्ययं भवति। तत्र
उपरिष्टात् इति अव्ययस्य विषये अत्र उच्यते। उपरिष्टात् इति अपि अव्ययं, परन्तु तद् वार्तिकेन परिगणितम् इत्यस्मात् इति कृत्वा ततः त्यप् प्रत्ययः न भवति, परन्तु औत्सर्गिकः शेषे इत्यनेन तत्र भवः इत्यादिषु अर्थेषु तद् अर्थः च उक्तः एव। उपरिष्टात् भवः औपरिष्टः इति। तर्हि उपरिष्टात् इति तकारान्तं यद् इदम् अव्ययं ततः अण् शेषे इत्यनेन, ततः अव्ययानां भमात्रे टिलोपः इत्यनेन वार्तिकेन उपरिष्टात् इति अव्यये, तस्य भसंज्ञा अस्ति एव, तर्हि तस्मिन् अव्यये वर्तते यः टिभागः स च आत् इति, तस्य लोपः भवति। उपरिष्ट इति लभ्यते आदिवृद्धि औपरिष्ट औपरिष्ट सुप्रत्ययः सस्य ऋत्वे विसर्गे सति औपरिष्टः इति रूपं सिद्धं भवति, एवं किल। तच्च वार्तिकमत्रैव पठितं। किम्? अव्ययानां भमात्रे टिलोपः। कः अर्थः? नाम अव्ययानि यानि भवन्ति तेषाम् अव्ययानां भसंज्ञा अस्ति चेत् पर्याप्तं। भसंज्ञा मात्रत्वेन एव तत्र टिलोपः भवति। परतः डित् कित् भित् इति किमपि अपेक्षितम् इति नास्ति। अतः इदं वार्तिकं श्रुतपूर्वं विचारितपूर्वं बहुषु प्रकरणेषु अस्य वार्तिकस्य अस्माभिः प्रयोगः कृतः वर्तते। तन्मूले अत्र आगत्य पठितं। समीचीनम्, एवं किल। ततः व्याख्याता किं कथयति तत् पश्यामः। उपरिष्टात् इति अव्ययस्य परिगणितेषु अनन्तर्भावात्, अर्थात् तत्रस्य अन्तर्भावः नास्ति, न त्यपु न भवति इति। अणि औपरिष्ट इति रूपम् इत्यर्थः। औपरिष्टः इति विशेष्यानुसारं। तर्हि अग्रे उच्यते कथमिह टिलोपः इत्यतः क्व औपरिष्टात् उपरिष्टात् अण् इत्यवस्थायाम् अव्ययानामिति तत्र कथयति वार्तिकमिदं। तच्च वार्तिकम् अस्माभिः पूर्वं पठितमेव। अग्रे भमात्रे इति वार्तिके एव उक्तं खलु। भमात्रे इति नाम कार्त्सने मात्रशब्दः। मात्रशब्दः तत्र कार्त्सने अर्थे वर्तते। कृत्स्नं नाम समग्रम् उच्यते। कृत्सनस्य भस्य अवयवस्य टेर्लोपः इति, किल। नाम कृत्स्नस्य नाम समग्रस्य भसंज्ञकस्य अव्ययस्य टेः लोपः भवति इति। तर्हि अणिपरतः भसंज्ञा भवति एव खलु। अणिपरतः पूर्वं विद्यमानस्य भसंज्ञा उच्यते एव खलु यचिभम् इत्यनेन। कथयति नस्तद्धिते इत्याद्युपाधिर्नापेक्षित इत्यर्थः। नस्तद्धिते इत्यस्य यद्यपि अत्र प्रवृत्तिः अपि नास्ति, यतः नान्तस्य भस्य टेर्लोपः स्यात् इति तेन उच्यते, परन्तु इत्यादि आदिशब्देन नाम आदिशब्देन तादृशम् अन्यत् किमपि विधानं प्रकृते टेर्लोपार्थं नापेक्षितम् इति। नान्तं पदमपेक्षितं, ततः नान्तस्य भस्य टेर्लोपः स्यात् तद्धिते परतः। प्रकृते तद्धितप्रत्ययः परतः अस्ति चेत् तत्रापि तत्तद्धितकारणात् अस्य अव्ययस्य भसंज्ञा यदि प्राप्यमाणा वर्तते तर्हि तस्य टेर्लोपः भवति, तावदेव। समीचीनम्। तर्हि तत्र इति व्याख्यात्र सम्पादितम्। अपि च मात्रशब्दः कार्त्सनयार्थे यत् स्वीक्रियमाणः अस्ति व्याख्यात्रा तत् केवलार्थे अपि भवति। भमात्रे नाम केवला भसंज्ञा अस्ति चेत् पर्याप्तं, परन्तु कार्त्सनयार्थे स्वारस्यं व्याख्यातुः किं तत्तु द्रष्टव्यं। कृत्स्नं नाम समग्रम्। अन्योपि अर्थः स्याद्वा तदर्थं कोशः द्रष्टव्यः कृत्स्नशब्दस्य। एवं किल। सकृत् पश्यामः एव। अन्यथा कृत्स्नम् इति
नैव जलम् इति कुक्षिः इति एकत्र अर्थः वर्तते। पुंलिङ्गे विशेषणत्वेन तु अशेषः इति, समस्तः तदेव समग्रः इत्यर्थः। अशेषः न शेषः अशेषः अर्थात् तदेव समग्रार्थः एव अत्र ग्राह्यः। परन्तु यचिभम् इत्यनेन तदेव समग्रस्य एव खलु उच्यते भसंज्ञा वा न वा? यचिभम् इति खलु उच्यते। यकारादि अकारादिः यदा परतः भवति, सर्वनामस्थानभिन्न स्वादौ यकारादौ अजादौ च प्रत्ययपरतः पूर्वं भसंज्ञं भवति इति तेन उच्यते। तर्हि कृत्सनस्य इति नाम समग्रस्यापि भसंज्ञा भवति इति मात्रशब्दस्य अर्थग्रहणेन विशेषः कः साधनीयः व्याख्यात्रा इति तु द्रष्टव्यम्। यथा तत्र यद्यपि सत्यं मात्रशब्दस्य तत्र विषये व्याख्यानं क्रियमाणम् अस्ति, मात्रशब्दस्य व्याख्यानं व्याख्यात्रा क्रियमाणमस्ति, अङ्गीक्रियते। परन्तु मात्रशब्दः तत्र कृत्सनार्थे एव न, अन्येषु अपि अर्थेषु वर्तते खलु। यथा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे तत्र एवार्थः स्वीक्रियते खलु, वचनानि एव विग्रहे। अतः कृत्सनस्य समग्रस्य भसंज्ञा तु सा तु भवति, यचिभम् इत्यनेन भसंज्ञा तु भवत्येव। अतः समग्रस्य भसंज्ञा इति पार्थक्येन कथनीयम् इति द्रष्टव्यम्। अपि च अव्ययानां भमात्रे टिलोपः, नाम केवला भसंज्ञा चेत् पर्याप्तम्। अन्यानि निमित्तानि तस्य नान्तत्वं वा अन्यद्वा किमपि अपेक्षितं न स्तद्धिते इत्यादि सूत्रेभ्यः यदपेक्षितं भवति तादृशं किमपि नापेक्षितमिति मात्रशब्देन अर्थः ज्ञातः भवति इति। एवं खलु। अतः तत्र अस्माभिः इत्थं कर्तव्यः विचारः। भवतु नाम अग्रे किं कथयति? व्याख्यातारं पश्यन्तु। नन्वेवं सति आरादिति अव्ययात् छस्य ईयादेशे टिलोपे आर्य इति स्यात्। आरात् इति अव्ययं वर्तते खलु। तत्र अव्ययानां भमात्रे टिलोपः नाम तस्मात् छ प्रत्ययः यदि कृतः शैशिके अर्थे, तर्हि छस्थाने ईयादेशः, ईयादेशे सति अच्परकत्वं लभ्यते। अच्परकत्वे सति तत्र आरात् इत्यस्य भसंज्ञा भवति। भसंज्ञत्वात् आरात् इत्यत्र विद्यमानः यः आत्, यथा उपरिष्टात् इत्यत्र अन्ते आत् आसीत् टिभागः, तद्वत् अत्रापि विद्यमानः यः टिभागः अस्ति आत्, तस्य टिभागस्य लोपः खलु स्यात्। तर्हि आर्यः इति प्रयोगः खलु स्यात्। अपेक्षितः तु कः प्रयोगः? अपेक्षितः तु प्रयोगः वर्तते तत्र आरातीयः इति। एवं खलु। आरातीयः इति प्रयोगः अपेक्षितः। शाश्वतीयः इति प्रयोगः अपेक्षितः। शाश्वत इति शब्दात् छ प्रत्यये शाश्वतीयः इति प्रयोगः अपेक्षितः। एवम् आरात् इत्यस्मात् आरातीयः आर्यः इति नापेक्षितः। एवं किल। तर्हि तत्र उच्यते, कथयति व्याख्याता, ईयादेशे टिलोपे आर्य इति स्यादित्यतः आह अनित्योऽयमिति। मूले पश्यन्तु। अनित्योऽयं बहिषष्टिलोपविधानात् इति। नाम अयम् अव्ययानां भमात्रे टिलोपः इदं विधानम् अथवा इदं यद्वार्तिकं वर्तते तदिदम् अनित्यं, नाम लक्ष्यं दृष्ट्वैव प्रवर्तते।
केषुचित् अव्ययेषु टिः नापेक्षितः अतः तत्र प्रवर्तते लोपाय। केषुचित् सत्सु निमित्तेष्वपि भसंज्ञा अस्ति चेदपि अस्य प्रवृत्तिः न भवति। तर्हि तत्र उच्यते किं भोः कुतः अनित्यत्वम् इति चेत् तत्र उच्यते समाधानं मूले बहिषष्टिलोपविधानात् इति। एवं किल तत्र भवन्तः अपत्यादिसाधारणप्रकरणे प्रथमेव प्रकरणे स्मरेयुः तत्र एकं वार्तिकं पठितं बहिषष्टिलोपो यञ्च बाह्यः इति रूपं साधितमासीत्। नाम बहिस् इति अव्ययस्य टिलोपः भवति तस्माच्च यञ् इति प्रत्ययः भवति इत्युच्यते। एवं खलु यदि अव्ययानां भमात्रे टिलोपः इति इदं वार्तिकम् अथवा अत्र उक्तः यः विषयः सः विषयः यदि नित्यः अभविष्यत् तर्हि तत्र तस्मिन् वार्तिके बहिषष्टिलोपः ञञ्च यञ् प्रत्ययविधाय नाम बहिषशब्दात् यञ् प्रत्ययविधायकवार्तिके तस्मिन् टिलोपविधानस्य अपेक्षा का न खलु अपेक्षा। अव्ययानां भमात्रे टिलोपः इत्यनेनैव तत्र टिलोपः सिद्ध्यति। बहिषशब्दात् यञ् इति प्रत्ययः तस्य य इति अवशिष्यते स च यकारादिः अतः यचिभम् इत्यस्य सूत्रस्य अवसरः वर्तते। अतः बहिस् इत्यस्य भसंज्ञा अपि अस्ति एव। भसंज्ञा अस्ति इति कृत्वा तर्हि तत्र एतेनैव अव्ययानां भमात्रे टिलोपः एतेनैव तत्र लोपः भवति स्म। तदपि वार्तिकमस्ति इदमपि वार्तिकम् अस्ति। बहिषष्टिलोपो यञ्च इदमपि वार्तिकं वर्तते अव्ययानां भमात्रे टिलोपः इदमपि वार्तिकं वर्तते। तर्हि अनपेक्षितं वचनं स्वयमेव कुर्यात् वा वार्तिककारः इति चेत् तथा न। तत्र बहिस् इत्यस्य टिलोपविधानं व्यर्थं सत् किं ज्ञापयति यदिदं टिलोपविधानम् अनित्यं क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। बहिस् आरात् शाश्वत् इत्यादिषु तत्र अस्य प्राप्तिः न भवति प्रवृत्तिः न भवति। परन्तु बहिस् इत्यत्र तु टिलोपः अपेक्षितः इति कृत्वा तत्र टिलोपः इति उक्तं। तत्र बहिषष्टिलोपो यञ्च इत्यत्र प्रकृते उभयोः शाश्वत अथवा आरात् इत्यनयोः टिलोपः नापेक्षितः इति कृत्वा प्रकृते तत्र किमित्युच्यते चेत् अनित्यत्वात् टिलोपः वार्यते। नाम अनित्यत्वादेव प्रकृते टिलोपो न भवति इति उच्यते। एवं किल। अतः प्रकृते तत्र आरात् इत्यत्र सत्यपि निमित्ते अस्य वार्तिकस्य अनित्यत्वात् टिलोपो न भवति। आरात् ईय आरातीय इति रूपं सिद्ध्यति। एवमेव शाश्वत ईय शाश्वतीय इति तदेव आराद्भवः अथवा शाश्वत भवः इत्यादि विग्रहाः अत्र भविष्यन्ति। आरात् शाश्वत इति शब्दात् ईय प्रत्ययः सति शाश्वतीयः आरातीयः इति रूपं सिद्धं भवति। एवं खलु। अतः बहिषष्टिलोपो यञ्च इति वार्तिकारम्भः अथ इति वार्तिकम् अव्ययानां भमात्रे टिलोपः इत्यस्य वार्तिकस्य अनित्यतायाः ज्ञापकं भवति इति अस्माभिः स्पष्टतया बुद्धौ स्थापनीयम्। समीचीनम्। ततः अयं विचारः अत्र सम्पन्नः। अग्रे तत्र वार्तिकमेकं वर्तते। किमुच्यते त्यब्नेर्ध्रुव इति वक्तव्यम् इत्यस्ति वार्तिकम्। तत्र वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः। प्रथमं पदं भवति त्यपु।
प्रथमाविभक्तेः एकवचनं भवति। नेः, नेः इति नि इत्यस्य पञ्चमीविभक्तेः एकवचनं भवति। तस्मादित्युत्तरस्य इति परिभाषा उपतिष्ठते। ध्रुवः, तत्र ध्रुवः इति प्रथमान्तं खलु, अथवा ध्रुवे इति सप्तम्यन्तमपि अत्र स्वीकर्तुं शक्यते। आं, सप्तम्यन्तमेव अस्ति, शाकल्यलोपवशात् यकारः न श्रूयते अयादेशानन्तरम्। इति अव्ययं वक्तव्यम् इति प्रथमान्तम्, एवं खलु। तत्र वार्तिकस्य अर्थः कः? नाम ध्रुवार्थे, ध्रुवः अर्थात् स्थिरः, स्थिरार्थः, स्थिरः इति अर्थः भवति ध्रुवशब्दस्य। ध्रुवार्थे तत्र नि इति अव्ययात्, प्रादिषु नि इति पठितं, तस्य च अव्ययसंज्ञा अपि अस्माभिः पठिता। अतः नि इति अव्ययात् त्यप् स्यात् ध्रुवे गम्ये इत्यर्थः। अतः तत्र प्रयोगः साध्यते नित्यः। तर्हि नि उपसर्गात् तदेव तत्र ध्रुवार्थे गम्ये माने, तर्हि अत्र नितरां भवः इति विग्रहः कर्तुं शक्यते। अर्थात् ध्रुवतया भवति, स्थिरतया भवति इत्यस्मिन् अर्थे नि इत्यस्मात् प्रकृते शैशिके अर्थे त्यपु इति प्रत्ययः अनेन वार्तिकेन। अतः नित्य, नित्य सुप्रत्ययः सस्यऋत्विसर्गे सति नित्यः विशेष्यानुसारम् इदं प्रवर्तते। शरीरं न नित्यं, मानवः न नित्यः, आत्मा नित्यः, एवं रीत्या प्रयोगाः शक्यन्ते। भाष्ये किमुक्तमिति व्याख्याता कथयन्नस्ति, नियतं भवं नित्यं, नाम अस्य विग्रहः इत्थं भाष्ये कृतः वर्तते। व्याख्यान्तरे नितरां भवः इत्यपि विग्रहः दृश्यते, परन्तु भाष्यकारेण तु नियतं भवं नित्यम् इति, तदेव नाम ध्रुवतया भवति, अथवा ध्रुवं यद्भवति, ध्रुवं यद्भवं तन्नित्यम् इति भाष्ये विग्रहः प्रदर्शितः वर्तते। समीचीनम्, इदमेकं वार्तिकं। ततः अग्रे वार्तिकान्तरं निसोगते, तत्रोच्यते निस्, तत्र निसः इति पञ्चम्यन्तं भवति, गते इति सप्तमीविभक्तेः एकवचनं भवति। तत्र वार्तिकस्य अर्थं कथयति व्याख्याता, निस् इत्यव्ययात् त्यपु वक्तव्यः गते गम्ये, अर्थात् गते इत्यस्मिन् अर्थे इति, गतः इति अर्थः यदि विवक्षितः भवति तदा तत्र त्यप् प्रत्ययः निस् इत्यस्मादपि भवति। सम्यक्। तत्र उदाहरणम् अग्रे साधयिष्यते, निष्ट्यः इति। गतः अर्थात् तदेव निर्गतार्थः अत्र आहत्य लब्धः भविष्यति। समीचीनं। व्याख्याता सूत्रार्थं कथितवान्, तदनन्तरं क्षन्तव्यः वार्तिकस्य अर्थं कथितवान्, ततः परं कथयति निस्त्य इति स्थिते सकारस्य पदान्तत्वात् कथयति आदेशप्रत्ययावयवत्वाभावाच्च षत्वे अप्राप्ते। प्रयोगः कः अपेक्षितः तदादौ बुद्धौ स्थापयन्तु। प्रयोगः अपेक्षितः निष्ट्यः। निस् इत्यस्मात् त्यपि सति निष्ट्यः इति प्रयोगः अपेक्षितः वर्तते। अतः तत्र प्रकृते निस् त्य इत्यवस्थायां षत्वं न प्राप्नोति,
कुतः तदेव कथयति पदान्तत्वात् अपदान्तस्य मूर्धन्यः इति अधिकारः लभ्यते खलु षत्वप्रकरणे। अतः प्रकृते निस् इति तु एकं पदं वर्तते, तस्य पदस्य अन्ते एषः सकारः वर्तते। कथयति पदान्तत्वात् आदेशप्रत्ययावयवत्वाभावाच्च। आदेशभूतः एषः सकारः नास्ति, पुनश्च प्रत्ययावयवभूतः अपि एषः सकारः नास्ति। यानि निमित्तानि आदेशप्रत्यययोः इति सूत्रस्य कृते अपेक्षितानि भवन्ति, तानि निमित्तानि प्रकृते न वर्तन्ते। षत्वाय यानि निमित्तानि अत्र अपेक्षितानि भवन्ति तानि न दृश्यन्ते। अतः सूत्रं किमपि आरब्धव्यं षत्वप्रकरणे एव, येन प्रकृते अपदान्तस्यापि अस्य सकारस्य, अनादेशभूतस्यापि अस्य सकारस्य, अप्रत्ययावयवभूतस्यापि अस्य सकारस्य षत्वं स्यात्। एवं खलु? मन्ये अत्र सूत्रस्य आवश्यकताम् अवगन्तुं भवन्तः नितरां समर्थाः, यतः शब्दाधिकारप्रकरणे तत्र अस्माभिः किमित्युच्यते आदेशप्रत्यययोः इति सूत्रम्, अपि च गतप्रकरणेषु तत्र षत्वसम्बन्धीनि सूत्राणि पठितानि सन्ति। षत्वप्रकरणञ्च त्रिपाद्यां भवति इत्यपि वयं जानीमः। समीचीनं। तर्हि निस्त्य इत्यवस्थायां षत्वम् अस्ति विधातव्यम् इति एतदर्थम् अग्रे षत्वप्रकरणस्य सूत्रस्य तत्र आरम्भः क्रियते। सूत्रं भवति इत्थं ह्रस्वात्तादौ तद्धिते इति। तत्र पदच्छेदः आदौ द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते ह्रस्वात्, पञ्चम्यन्तं वर्तते। द्वितीयं पदं वर्तते तादौ, सप्तमी विभक्तेः एकवचनं वर्तते। तद्धिते, तद्धिते इति सप्तमी विभक्तेः एकवचनं वर्तते। सम्यक्। तत्र तः आदिः यस्य सः तादिः इति, तादि इत्यस्य विग्रहः अपि ज्ञेयः। तः आदिः यस्य सः तादिः, सः अस्माकं सविधे कः अस्ति उदाहरणे? त्य इति प्रत्ययः। तस्य आरम्भे तकारः अस्ति एव खलु। तस्मिन् तादौ सप्तमी विभक्तिः भवति, अतः तत्र तस्मिन् इति निर्दिष्टे इति तत्र द्रष्टव्यं। नाम तादौ परे परतः सस्य शः स्यात्। नाम प्रकृते अत्र किं किम् अनुवर्तते, अनुवृत्तिं विधाय प्रकृते सूत्रार्थः पूर्तिं प्रति नेयः। न चेदं सूत्रं तद्धितप्रकरणस्येति बुद्धिः कर्तव्या। अतः अष्टाध्याय्यां त्रिपाद्याम् इदानीं बुद्धिः कर्तव्या। तत्रत्यः सूत्रक्रमः पुरतः अथवा बुद्धौ स्थापनीयः। एतत् सूत्रं प्रति इतः पूर्वं पठितात् सूत्रात् सहे साडस्सः, नाम इतः पूर्वं पठितेषु सूत्रेषु सहे साडस्सः इत्यस्मात् सूत्रात् सः इति अनुवर्तते। इणकोः इति अधिकारः अत्र लभ्यते। नुं विसर्जनीय शर्व्यवायेऽपि इति अधिकारः च, अपदान्तस्य मूर्धन्यः इत्यपि अधिकारः, तयोर्दिवावचसंहितायाम् इत्यपि समग्रं सूत्रं। नाम इति सर्वेषामपि सूत्राणां तत्र एतेषु सूत्रेषु तत्र विद्यमानानाम् अधिकाराणाम् अथवा अधिकारवचनानाम् अत्र अनुवर्तनं भवति। ते अधिकाराः अत्र लभ्यन्ते। अपदान्तस्य इति एतस्य अधिकारः नास्ति। अपदान्तस्य मूर्धन्यः इत्यस्मात् अपदान्तस्य इति न अत्र आयाति। कुतः? व्याख्यानात्। अस्तु, इदानीं सूत्रार्थः कर्तव्यः। व्याख्यातारमपि पश्यामः। किं कथयति? इणकोः इत्यतः इणग्रहणम् अनुवर्तते। आम्, तदपि खलु अनुवर्तनीयम्। इणकोः, तद् उक्तमेव। अस्तु, ततः अग्रे किं कथयति?
सहेस्साडस्सः इत्यतः स इति षष्ठ्यन्तमनु वर्तते। अपदान्तस्य मूर्धन्यः इत्यतः मूर्धन्य इति च तदाह। तत्सर्वम् अस्माभिः विचारितं। तदाह किमाह तत् पश्यन्तु। ह्रस्वात् इणः परस्य। इणः इति कुतः आगतः इति भवन्तः जानन्ति। नाम इणादयः ये शब्दाः साक्षात् सूत्रे न श्रूयन्ते ते अस्माभिः अनुवृत्त्या स्वीकृताः इत्यर्थः। सूत्रार्थं पश्यन्तु। ह्रस्वात् इणः परस्य, नाम ह्रस्वः यः अस्ति इणप्रत्याहारस्थः वर्णः तस्मात् परस्य षः नाम षत्वं भवति कदा तादौ तद्धिते परतः। नाम तादृशः तद्धितसंज्ञकः वर्णः यः तकारादिः भवति तादृशे तकारादौ परतः। एवं खलु इति सूत्रस्य अर्थः। इदानीम् उदाहरणं प्रविशामः। का स्थितिः आसीत्? निस् त्य। पश्यन्तु, इण् क्व अस्ति इति चेत् नकारात् परतः अस्ति। कः च सः इति चेत् इकारः। ततः परतः सकारः अस्ति इति चेत् अस्ति। तत्र विद्यमानः स इति वर्णः निस्। तस्मात् परतः तद्धितप्रत्ययः अस्ति वा? अस्ति। कः सः? त्यप्। तस्य त्य इति अवशिष्टं भवति, अवशिष्टः भवति। सः किं तकारादिः अस्ति वा इति चेत् अस्ति। तत्र तकारः अस्ति। अतः यद्यद् अस्मै अपेक्षितं सूत्राय तत्तत्सर्वं लब्धम्। अतः षत्वं कुर्मः। निषत् निषत्य। निषत्य इत्यवस्थायां ष्टुनाष्टुः इत्यनेन सूत्रेण ष्टुत्वं भवति। निष्ट्य मेलनेन निष्ट्य सुसस्य ऋत्वविसर्गे सति निष्ट्यः इति प्रयोगः भवति सिद्धः। तदेव कथयति व्याख्याता। त्यपि सस्य षत्वे तकारस्य ष्टुत्वेन टः इति। तत्र उदाहरणवाक्यं पश्यन्तु। नाम यस्मिन् वाक्ये ग्रन्थकारेण उदाहरणं प्रस्तुतं तद्वाक्यं पश्यामः। किं कथयति चेत् निर्गतः वर्णाश्रमेभ्यः निष्ट्यः चण्डालादिः इति। वर्णाश्रमधर्माः केचन भवन्ति, एवं खलु। तत्तद्वर्णसम्बन्धिनः तत्तदाश्रमधर्माः भवन्ति। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, संन्यासाश्रमः च इति आश्रमचतुष्टयम् अस्माकं सनातनवैदिकपरम्परायां भवन्ति, एवं खलु। अतः ततः यः निर्गतः, शैक्षिकः एव अर्थः एषः, सः तदेव सः कश्चन चण्डालः, सः चण्डालः इत्युच्यते। पश्यन्तु, अस्माकं शास्त्रे तथा महत्त्वमस्ति आश्रमपरिपालनस्य। सः चण्डालः आश्रमपरिपालनं न करोति। अतः वर्तमाने ते सर्वेपि वृद्धाः, सद्य वृद्धानां विषये उच्यते, पश्चात् अन्येषां विषये अपि कथयिष्यामि, न एवं विनोदाय एव। ये तत्र 25 वर्षाणि निश्चितानि भवन्ति खलु प्रत्येकम् आश्रमाय। 75 वर्षात् ऊर्ध्वमपि गृहे एव तिष्ठन्ति, सन्न्यासं न गृह्णन्ति, सन्न्यासं न स्वीकुर्वन्ति। तर्हि तस्य कः अर्थः? ते सन्न्यासाश्रमात् निर्गतः, आश्रमधर्मात् स्वाश्रमधर्मात् निर्गतः, अर्थात् स्वकीयम् आश्रमं न प्रविशति, ततः बहिरेव अस्ति, नाम गार्हस्थ्ये एव अस्ति इतोपि। अतः सः चाण्डालः इति। एवमेव गार्हस्थ्ये सन्नेव पुत्रादीन् त्यक्त्वा सन्न्यस्तः, अथवा ब्रह्मचारी सन् सम्यक्तया ब्रह्मचर्यं न पालयति, दुष्टानि कार्याणि करोति, सः चण्डालः, चाण्डालः इति। चाण्डालशब्दस्य च अर्थः अपि
विशिष्टः भवति कोशः तदर्थं द्रष्टव्यः भवद्भिः भवतु नाम कदाचित् अग्रे चर्चायाम् आगच्छेत् सद्यः अयमेव चाण्डालः कः निष्ठ्यः यः वर्णाश्रमधर्मान् न परिपालयति ततः निर्गच्छति अतः निर्गतः वर्णाश्रमेभ्यः यः सः निष्ठ्यः भवति इति शैशिके अर्थे गम्यमाने विशिष्टा काचित् व्यवस्था अस्माभिः विशिष्टे कस्मिंश्चित् अर्थे दृष्टा समीचीनम् भवतु नाम इदानीं तत्र वयम् अग्रे अत्र एकं वार्तिकं पठ्यते तद् वार्तिकं पठामः वार्तिकं च भवति एवम् आम् अरण्याणः इति वार्तिके द्वे पदे भवतः अरण्यात् इति एकं पदं भवति अरण्य इति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति णः णः इति प्रथमा विभक्तेः एकवचनं भवति समीचीनं व्याख्याता कथयति वक्तव्य इति शेषः अर्थात् अरण्यात् अर्थात् अरण्य इति शब्दात् ण इति प्रत्ययः वक्तव्यः जातादि अर्थेषु अथवा शैशिके अर्थे गम्यमाने इति शैशिके अर्थे विवक्षिते इत्यर्थः भवतु किमुदाह्रियते आरण्याः सुमनसः इति इत्युदाह्रियते सुमनसः इति तत्र सुमनस् शब्दः पुष्पार्थे प्रयुक्तः भवति वाङ्मये तत्र कथयति तत्र कोशप्रामाण्यं ददाति व्याख्याता किं कथयति स्त्रियः सुमनसः पुष्पं सुमनस् शब्दः स्त्रीलिङ्गे उदाहृतः अतः विशेष्यपदमत्र सुमनसः तस्य विशेषणम् आरण्याः इति स्त्रीलिङ्गे विद्यमानम् अस्माभिः साधनीयं वर्तते सम्यक् अतः तत्र इत्थं विगृह्यते विग्रहः इत्थम् उच्यते कथम् अरण्ये भवाः इति अथवा शैशिकः अर्थः तत्र गृहीतुं शक्यते यः कोऽपि युक्तियुक्तः उचितः कथयति इत्यर्थे णप्रत्यये टापि अरण्य इति शब्दात् णप्रत्ययः भवति अरण्य ण आदिवृत्ति आरण्य ण इत्यस्य खलु अवशिष्यते णकारस्य इति संज्ञा भवति आरण्य भत्वात् अलोपः एवं खलु आरण्य आरण्य इति एवं खलु आरण्य इत्यस्मात् ततः टापि सति आरण्य इति रूपं भवति आरण्य इति शब्दस्य प्रथमाविभक्तेः बहुवचने आरण्याः इति रूपं भवति इमाः सुमनसः आरण्याः वर्तन्ते अर्थात् वने यानि पुष्पाणि भवन्ति तानि इत्युच्यन्ते सुमनसः इति बहुवचने एवं किल अतः सुमनाः सुमनसौ सुमनसः इत्येवं रीत्या तत्र स्त्रीलिङ्गे अपि रूपाणि ज्ञेयानि कथयति अणकुतः नोक्तम् इति शङ्क्यते अग्रे अणकुतः नोक्तम् अण इति कुतः उच्यते इति तत्र शङ्क्यते अणितु ङीप् स्यात् इति भावः टिड्ढाणे द्वयसजित्यनेन तर्हि आरणी एवं नैव आरण्य इति शब्दात् किल विधानम् आम् आरण्यी इति आरण्यः सुमनसः इति अनिष्टः प्रयोगः स्यात् प्रयोगस्तु कः अपेक्षितः आरण्याः इमाः सुमनसः इत्येव प्रयोगः अपेक्षितः भवति समीचीनम् ततः इदं वार्तिकम् अत्र सम्पन्नं भवति ततः अग्रिमं वार्तिकं पश्यामः दूरादेत्यः इति अस्ति अग्रिमं वार्तिकं वार्तिकस्य पदच्छेदं पश्यामश्चेत् दूरात् इति एकं पदं पञ्चम्यन्तं भवति एत्यः एत्यः इति
प्रथमाविभक्तेः एकवचनं भवति। कः अर्थः वार्तिकस्य? दूर इति शब्दात् शैशिके अर्थे एत्य इति प्रत्ययः वक्तव्यः इत्यर्थः। एवं खलु? एतेन यः प्रत्ययः भवति सः प्रत्ययः अस्ति एत्य इति। तर्हि तत्र उच्यते, उदाह्रियते किं? दूरेत्यः। तत्र शैषिकः अर्थः कः स्वीकृतः? दूरादागतः, दूरेत्यः। दूरे भवः इति वा अर्थः इत्यपि तत्र स्वीकृतम्। अग्रे उच्यते आं तत्र दूर एत्य इति खलु स्थितिः भवति। दूर एत्य इत्यवस्थायां दूर इत्यत्र विद्यमानः यः अकारः तस्य अव्ययानां भमात्रेटि लोपः इत्यनेन लोपः, अतः दूर एत्य। अन्यथा दूरैत्य इति अनिष्टः प्रयोगः स्यात्। अतः प्रकृते तत्र दूरशब्दात् एत्य प्रत्ययः सति तदेव व्याख्याता अग्रे कथयन्नपि अस्ति। दूरादिति अव्ययात् एत्य प्रत्यये अव्ययानां भमात्रेटि लोपः इति लोपः इत्यर्थः। समीचीनम्। अतः दूरेत्यः इति प्रयोगः सिद्धः भवति। अतः दूरात् आगतः दूरे वा भवः, सः दूरेत्यः भवति इति विशिष्टः कश्चन प्रयोगः। समीचीनम्। ततः अग्रे वार्तिकं पुनः उत्तरादाहं इति। कथं वार्तिकस्य पदच्छेदः? उत्तरात् इति पञ्चमी विभक्तेः एकवचनं। ततः आहं इति प्रथमाविभक्तेः एकवचनं। कः अर्थः? उत्तर इति शब्दात् आहं इति प्रत्ययः भवति शैशिकेषु अर्थेषु। व्याख्याता कथयति, वाच्य इति शेषः नाम उत्तरशब्दात् आहं इति प्रत्ययः वक्तव्यः इति कथयति। समीचीनं। तस्य विग्रहं प्रदर्शयति किं नाम प्रयोगः साधनीयः अस्ति। औत्तराहः इति तस्य विग्रहं प्रदर्शयति। उत्तरस्मादागतः उत्तरस्मिन् भवः इति वा अर्थः। उत्तरस्मात् आगतः अथवा उत्तरस्मिन् भवः सः औत्तराहः भवति इति। अतः उत्तर इति शब्दात् सर्वनामसंज्ञकात् प्रकृते आहं इति प्रत्ययः भवति। आहं इति ङित्, अतः आदिवृद्धिः। औत्तर आह इति आहयः किम् अवशिष्यते? आहयः आह इत्येव अवशिष्यते। अतः औत्तर आह भत्वात् अकारलोपः। इदं तु अव्ययं न एवं किल? अतः प्रकृते यस्य इत्यनेन अकारलोपः। औत्तर आह एवं किल? अतः औत्तराः। अपि च उत्तरशब्दस्य विकल्पेन सर्वनामसंज्ञा भवति। अतः प्रकृते उत्तरे भवः इत्यपि वयं विग्रहं कर्तुं शक्नुमः। सोऽपि विग्रहः युज्यते। अतः उत्तरशब्दात् आह इति परतः आदिवृद्धौ भत्वात् अलोपः औत्तर आह औत्तराः सुप्रत्ययः सस्य ऋत्वविसर्गे सति औत्तराहः इति रूपं सिद्धं भवति। उत्तरभारतीयाः ये सन्ति अथवा उत्तरस्मिन् भवाः अथवा उत्तरे भवाः ये केपि तत्र अथवा यत्किमपि तद् औत्तराहम् अथवा औत्तराहः इति उच्यते। समीचीनम्। तत्र व्याख्याता कथयति अग्रे औत्तर इति त्वसाधु इति। कैश्चित् उत्तरे भवः इत्यादिषु अर्थेषु औत्तर इति प्रयोगः उच्यते। सः प्रयोगः न युज्यते। आहं इत्येव तत्र अस्माभिः प्रत्ययः विधातव्यः इति एतावान् विशेषः वस्तुतः इदं सर्वमपि प्रपञ्चनं वस्तुतः अव्ययात्यप् इति सूत्रगतं वर्तते।
यद्यपि तत्र अव्ययविषयिणी व्यवस्था अस्माभिः इतोपि अग्रे पठनीया वर्तते, सा उत्तरोत्तरम् अग्रे पठिष्यते। अद्यतनपाठे तावत् एतावन्तमेव विषयं वयं अत्र उपसंहरन्तः स्मः। अग्रिमं सूत्रमादाय अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। मङ्गलं। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु शैक्षिकप्रकरणस्यास्य चतुर्थः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।